वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गं टाङ् असिङ् असामिनात् स्याः सुपि च इति सूत्राणि पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमं सूत्रं यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गम् इति सूत्रस्य व्याख्यानं। द्वितीयः अंशः यस्मात् प्रत्ययविधिः इत्यत्र विधिग्रहणस्य किं प्रयोजनं, यदि विधिग्रहणं न स्यात् स्त्री इयति इयत् प्रत्ययः भवति तस्मिन् परे स्त्री इत्यस्य अंगसंज्ञायाम् अचिश्नुधातुभ्रुवाम् इयङापत्तिः दोषः प्रदर्शितः। तृतीयः अंशः विधिग्रहणस्य अन्यदपि फलं शेखरे प्रतिपादितं वर्तते भनक्ति इति। यस्मात् प्रत्ययविधिः तदादिग्रहणस्य किं फलं, यदि तदादि इति न स्यात् तर्हि को वा दोषः इति विचारः। चतुर्थः अंशः यस्मात् प्रत्ययविधिस्तदादि प्रत्यये अंगं प्रत्यये इति सप्तम्यन्तस्य प्रत्ययग्रहणस्य किं प्रयोजनम् इति विचारः। अन्तिमः अंशः टाङ् असिङ् असामिनात् स्याः सूत्रस्य व्याख्यानम्। एवं सुपि च इति सूत्रस्यापि व्याख्यानम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम्। यस्मात् प्रत्ययविधिः तदादि, तदादि इत्यत्र तच्छब्दः वर्तते। तच्छब्दस्य को वा अर्थः इति आकाङ्क्षा जायते। आकाङ्क्षा पूरणाय किमुक्तं यस्मात् इति। यस्मात् प्रत्ययविधिः यदि विधिग्रहणं न स्यात् तर्हि स्त्री इयति इत्यत्र स्त्री ईकारस्य इयङापत्तिः अचिश्नुधातुभ्रुवाम् अजादिप्रत्ययपरत्वेन इयङापत्तिः दोषः। तदादि तदादिग्रहणस्य यस्मादिति सूत्रे किं फलम् इत्युक्तौ विकरण विशिष्टस्य अंगसंज्ञार्थं तदादिग्रहणं। भवामि भविष्यामि भव इति विकरण विशिष्टस्यापि अंगसंज्ञा संपादनाय तदादिग्रहणं कृतम् इति विचारः। प्रत्यय विशिष्टस्य ततोप्यधिकस्य वा मा भूत् तदर्थं प्रत्ययग्रहणं प्रत्यये इति मूले उक्तं। तस्य विवरणं। ततः टाङ् असिङ् असामिनात् स्याः अंगाधिकारस्थम् इदं सूत्रम्। अंगस्य इति अधिक्रियते विभक्ति विपरिणामेन तत्र समानाधिकरण्यानुरोधात् अंगस्य अंगात्, अतः अंगात् तदन्तविधिः। एवं रीत्या विचारः। सुपि च दीर्घविधायकं सूत्रम्। अत्र यस्मिन् विधिस्तदा दावल्ग्रहणे इति तदादिविधिः अत्र विशेषः। ययादौ सुपि परे अदन्तस्य अंगस्य दीर्घः भवति। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गम् अंगसंज्ञाविधायकम् इदं सूत्रम्। यस्मात् इति यस्मादित्यनेन प्रकृतिः यच्छब्देन प्रकृतिः गृह्यते। यस्मात् प्रकृतिभूतात् तदादि तत् आदिः यस्य तत् तदादि तच्छब्देन प्रकृतिः परामृश्यते। परन्तु यदि यस्मात् इति पदं नास्ति तर्हि तच्छब्देन कस्य परामर्शः इति संशयः जायते। आकाङ्क्षा शान्त्यर्थं यस्मात् इति पदमुपात्तम्। अतः यस्मात् प्रकृतिभूतात् इत्युक्तत्वेन तच्छब्देन प्रकृतेः परामर्शः। यस्मात् प्रत्ययः विधीयते तत् प्रकृतिरूपम् आदिः यस्य तत् तस्मिन् प्रत्यये परे अंगसंज्ञा इति एवं रीत्या
अर्थः उपलभ्यते। यदि यस्मादिति पदं नास्ति तर्हि तच्छब्देन सर्वनाम्ना तत्परामर्शः नैव सम्भवति। तदानीं तदादि इति असम्बद्धं स्यात्। कस्य परामर्शः तच्छब्देन इति तत्र संशयः, अतः असम्बद्धं तदादिग्रहणं स्यात्। वृत्तौ नाम मूले यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेङ्गं यः प्रत्ययः यस्मात् क्रियते इति यः प्रत्ययः यच्छब्दस्य अध्याहारः कृतः। कुतः? प्रत्यासक्ति लभ्यः। यः प्रत्ययः यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् प्रत्यये परे यः प्रत्ययः तस्मिन् प्रत्यये परे एव पूर्वस्य अंगसंज्ञा इति। अत्र शंका जायते। संज्ञासूत्रमिदं प्रत्यये इति सप्तम्यन्तं पदं, तर्हि तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषासूत्र सहकारेण प्रत्यये परे इति वक्तव्यं। परन्तु यस्मादिति संज्ञासूत्रम् एवं तस्मिन् इति परिभाषासूत्रम् उभयोरपि गुणत्वं, तदानीं गुणानाञ्च परार्थत्वादसम्बन्धः समत्वात् स्यात् इति न्यायः। गुणानां परार्थत्वम्, अतः परस्परम् उपकार्योपकारक भावः नैव वर्तते। तर्हि यस्मात् इति संज्ञासूत्रं कथं परिभाषायाः अत्र उपस्थितिः परे इत्यर्थः कथं लभ्यते इति प्रश्नः जायते। तस्य समाधानमुक्तं। गुणः गुणाः गुणानाञ्च परार्थत्वादिति शङ्का कृता। इदानीं समाधीयते। गुणः कृतात्मसंस्कारः प्रधानं प्रतिपद्यते, प्रधानस्योपकारैः तथा भूयसि वर्तते इति न्यायस्वरूपम्। गुणः कृतात्मसंस्कारः प्रधानं प्रतिपद्यते इति। कृत आत्मसंस्कारः तत्र दृष्टान्तः प्रदर्शितः। एलादि संस्कृतं पानीयं पुरुषस्य उपकारकं भवति। एलादि सुगंध द्रव्य विशेषाः पार्थक्येन वर्तन्ते। तेषां सर्वेषामपि गुणत्वमेव। तथापि एलादि संस्कृतं पानीयं पुरुषस्य उपकारकं भवति। अत्र गुणानामपि प्रधानस्य परस्पर सहकारेण, अर्थात् गुणः कृतात्मसंस्कारः प्रधानम् उपकरोति। एवं प्रकृतेपि प्रधानस्य उपकारकत्वं दृश्यते। कथं गुणानाम् आत्मसंस्कारेण प्रधानोपकारकत्वम् इति आलोचनीयम्। परिभाषा सहकारेण बोधजनकं सत् विधिशास्त्रोपकारकं भवति। यदि प्रत्यये परे इति नास्ति तर्हि अंगसंज्ञा कुत्र उपकारकं भवति? विधिदेशे। यत्र यत्र अंगसंज्ञा वर्तते, अंगसंज्ञायाः उपकारः वर्तते, तत्र एतत् सूत्रं तत्र उपतिष्ठते। परन्तु यदि प्रत्यये परे इति संपूर्णस्य अर्थस्य उपस्थितिः नास्ति तर्हि विधिशास्त्रोपकारकत्वं परिपूर्णतया कर्तुं नैव शक्यते। अतः परिभाषा सहकारेण बोधजनकं भवति, अर्थात् विधिशास्त्रोपकारकं भवति। अतः गुणः कृतात्मसंस्कारः प्रधानं प्रतिपद्यते। अतः अत्र अस्य संज्ञासूत्रत्वेपि परिभाषासूत्रस्य उपस्थितौ बाधकं किमपि नास्ति। तदादि इति समुदायस्य स्यात् इति किल। सः तत् आदिः यस्य तत्, सः अथवा तत्, तदादि इति शब्दस्वरूपं। तत् आदिः यस्य तत् इति बहुव्रीहिः। तदानीं
समुदायस्यैव स्यात् अवयवस्य नाम प्रकृतेः अंगसंज्ञा न स्यात् इति शंका कृता। तस्य समाधानमुच्यते व्यपदेशिवदेकस्मिन् इति अस्ति काचित् परिभाषा। एकस्मिन् व्यपदेशिवत् यथा एक एव पुत्रः तत्र अयं मे ज्येष्ठः अयं मे मध्यमः अयं मे कनिष्ठः एकस्मिन् ज्येष्ठत्व मध्यमत्व कनिष्ठत्वादि व्यवहारः एवमेव केवल प्रकृतावपि तदादित्व व्यवहारः। व्यपदेशिवदेकस्मिन् प्रकृते किमायातं भूधातोः लटि प्रथम पुरुषैकवचने तिप्रत्ययः शप्रत्ययः भू आ ति अत्र भू धातोः तिप्रत्ययः शब् निरूपितम् अंगं भू भवति भू आ भवति तदादि भू इति न स्यात् किल इत्युक्तौ प्रागुक्तरीत्या प्रकृतेरपि तदादित्वं वर्तते। अतः यथा भू आ अंगं भवति एवं शब् निरूपितम् अंगम् अत्र एवं उपपादनं कार्यं। शब् निरूपितम् अंगं तिब् निरूपितम् अंगम् अन्यत् शब् निरूपितम् अंगम् अत्र ग्राह्यं। शब् निरूपितम् अंगं भू इति परन्तु तदादि एक एव वर्तते शब्दः तदादित्वं कथम् इति प्रश्नः। व्यपदेशिवदेकस्मिन् केवल प्रकृतावपि तदादित्व व्यवहारः। अतएव भू इत्यस्य अंगत्वात् सार्वधातुकार्थधातुकयोः इति गुणः सिद्ध्यति। विधिग्रहणं किमर्थम् इति प्रश्नः। यदि विधिग्रहणं न स्यात् तर्हि स्त्री इयति इति अत्र विधिग्रहणाभावे कथम् अर्थः वर्तते यस्मात् यः प्रत्ययः विधीयते इति नास्ति परत्वेन श्रूयते तस्मिन् परे अंगसंज्ञा इति तदादि शब्दस्वरूपम् अंगसंज्ञं भवति। प्रकृते स्त्री इयति अयं प्रत्ययः प्रत्ययपरत्वेन स्त्री इत्यस्य अजादि प्रत्ययपरत्वेन इयङापत्तिः दोषः। इयति तस्य प्रत्ययत्वं कथम् इति ज्ञातव्यम्। यदं परिमाणम् अस्य इदं शब्दात् किमिदिभ्यां वोघः किम् इदं किमिदंभ्यां वोघः किं शब्दात् इदं शब्दात् परिमाणार्थे इदं परिमाणमस्य इति तेन सूत्रेण वतु प्रत्ययः। अनेनैव सूत्रेण वस्य घादेशः आयनेयी इत्यादिना इयादेशः। तर्हि इदं किं भवति इयत् इदं किमोरीष्की इति सूत्रम्। इदं शब्दस्य ईश् इति आदेशः। इदं शित्वात् सर्वादेशः ई इयत् यस्येति च ईकारस्य लोपः। इयत् उगितश्च स्त्रियां ङीपि इयति इति। प्रकृते यदि विधिग्रहणं न स्यात् तर्हि अजादि प्रत्यय परत्वं वर्तते। प्रत्यये परे स्त्री शब्दस्य अंगसंज्ञा तर्हि अचिश्रुधातुभ्रुवां तेन सूत्रेण इवर्णान्तस्य अंगस्य इवर्णान्तं भवति। इवर्णान्तम् अंगं नाम प्रत्यये परे अंगम् इयं प्रसज्येत अयं दोषः। विधिग्रहणे कृते तर्हि दोषपरिहारः कथम् यस्मात् इति ल्यब्लोपे पंचमी यमुद्दिश्य प्रत्ययः विहितः यमुद्दिश्य इति यस्मात् यमुद्दिश्य प्रत्ययः विहितः तस्मिन् परे तदादेः अंगसंज्ञा
प्रकृते वतुपः कस्मात् इत्युक्तौ वतुप्रत्ययः इदं शब्दात् विहितः। स्त्री शब्दात् वतुपः विहितत्वं नास्ति। अतः वतु यस्मात् प्रत्ययः विधीयते तस्मिन् परे तदादि शब्दस्वरूपस्य अंगसंज्ञा। प्रकृते तादृशस्थितेः अभावेन स्त्री शब्दस्य अंगसंज्ञायाः अभावात् अचिश्नुधातु भ्रुवाम् इति सूत्रेण इयम् आपत्तिः नास्ति। अत्र आक्षेपः क्रियते विधिग्रहणं मास्तु, स्त्री इयति तत्र इयं प्राप्नोति किल इत्युक्तौ प्रकारान्तरेण इयं तत्र वार्यते। कथं वार्यते? असिद्धवदत्राभात् इति असिद्धत्व बोधकं सूत्रम्। आपादपरिसमाप्तेः आभीयं षष्ठाध्याये चतुर्थपादे 22 सूत्रम् एतद्भवति। आभीयम् आपादपरिसमाप्तेः। अस्य को वार्थः? असिद्धवत् अत्र आभात् समानाश्रये समाननिमित्तके, समानाश्रये नाम समाननिमित्तकं, समाननिमित्तके आभीये कर्तव्ये समाननिमित्तकम् आभीयं कार्यम् असिद्धं भवति इति अस्य सूत्रस्य अर्थः। इयति प्रकृते समन्वयं कुर्मः। आभीयं यस्येति च इति ईकारलोपरूपं लोपात्मकं कार्यं। प्रकृते ईकारलोपस्य असिद्धत्वेन केन सूत्रेण? असिद्धवदत्राभात्। अनेन इयङादेशे कर्तव्ये असिद्धवदत्राभात् ईकारलोपस्य असिद्धत्वेन तेन व्यवधानात् अजादिप्रत्यय परत्वं नास्ति। तर्हि इयम् आपत्तिः नास्ति किल? विधिग्रहणं किमर्थम् इति प्रश्नः समाधीयते। समानाश्रये आभीये कर्तव्ये समानाश्रयम् आभीयम् असिद्धं भवति। नाम उभयोरपि समाननिमित्तकत्वं समानाश्रयत्वम् अपेक्ष्यते। किं तत् समानाश्रयत्वम् इति पर्यालोचनीयम्। असिद्धत्वाश्रय शास्त्र संबंधि निमित्त समुदाय अन्यूनानतिरिक्ताश्रयकत्वं समानाश्रयत्वम्। असिद्धत्वाश्रय शास्त्र संबंधि यत् शास्त्रम् असिद्धं भवति इति भवता उच्यते, तत्संबंधि निमित्तानि यावन्ति वर्तन्ते, तादृश शास्त्र संबंधि निमित्तानि यावन्ति वर्तन्ते तावन्ति यदि अस्य कार्यस्यापि अर्थात् अस्य शास्त्रस्यापि अपेक्ष्यन्ते तदानीम् उभयोः समाननिमित्तकत्वम्। प्रकृते स्त्रियाः यस्येति च ईकारलोपः अचि, स्त्रियाः अत्रापि अचि, अजादौ प्रत्यये परे उभयत्र तुल्यम्। अचिश्नुधातुभ्रुवाम् उभयत्र तुल्यम्। अचिश्नुधातुभ्रुवाम् इति सूत्रेण इयम् आदेशः। एवं यस्येति च इति सूत्रेण ईकार लोपः। यस्येति च इति अत्र स्त्री शब्दस्य इयम् आदेशः विधीयते। केन सूत्रेण? स्त्रियाः इति सूत्रेण। अचिश्नुधातुभ्रुवाम् एवं स्त्रियाः। अजादौ प्रत्यये एव तत्र विप्रतिपत्तिः नास्ति, परन्तु स्त्रीत्वम् अत्र अधिकतया अपेक्ष्यते। यस्येति च एतदपेक्षया स्त्री शब्दस्य स्त्रीत्वम् अधिकतया अपेक्ष्यते, अर्थात् समानाश्रयत्वं नास्ति। समानाश्रयत्वम्
అసిద్ధవదత్రాభాత్ ఇత్యనేన కిముక్తం ఇయంగి కర్తవ్యే లోపస్య అసిద్ధత్వం ఇది కిల పూర్వముక్తం. ఇదానీం అసిద్ధవదత్రాభాత్ ఇది సూత్రస్య ప్రవృత్తిరేవ నాస్తి. యది ప్రవృత్తిః నాస్తి తర్హి విధిగ్రహణం అత్ర ఆవశ్యకం. కుతః ఇయంగాదేశ వారణాయ. ఇయంగాదేశः కేన సూత్రేణ స్త్రియాః ఇతి సూత్రేణ ఇది చింతనీయం. స్త్రీ శబ్దస్య అత్ర ఆధిక్యం, అతః సమానాశ్రయత్వం నాస్తి. అతః ఇయంగి కర్తవ్యే యస్యేతి చ ఇతి లోపస్య అసిద్ధత్వం న. విధిగ్రహణే దోషः నాస్తి. పునః ఆక్షేపः క్రియతే విధిగ్రహణే కృతేపి అత్ర దోషः తదవస్థ ఏవ. కుతః స్త్రీ శబ్దాత్ సుప్రత్యయः కృతः. హలింగ్యాభ్యో దీర్ఘాత్ సుతిస్య పృక్తం హల్ లోపः కృతः. స్త్రీ శబ్దాత్ విహిత సుప్రత్యయ నిరూపిత అంగసంజ్ఞా స్త్రీ ఇత్యస్య వర్తతే. అజాది ప్రత్యయ పరత్వం వర్తతే. అతః ఇయంగాపత్తిః ఇది ఆక్షేపः. తస్య సమాధానముచ్యతే స్త్రియాం అంగస్య ఇది అధిక్రియతే. అజాది ప్రత్యయత్వం ఏవం అంగసంజ్ఞ ఉభయం ప్రత్యాసత్య అజాది ప్రత్యయ నిరూపితత్వమేవ అంగత్వం అత్ర స్వీక్రియతే. అజాది ప్రత్యయ నిరూపిత అంగత్వం, నిరూపితం అంగత్వం, అంగసంజ్ఞ. ప్రకృతే వతుప్ తన్నిరూపిత అంగత్వం స్త్రీ శబ్దస్య ఆనేతుం శక్యతే వా న వా ఇది పర్యాలోచనీయం. వతు ప్రత్యయః ఇదం శబ్దాద్ విహితః నతు స్త్రీ శబ్దాత్. అతః అత్ర అజాది ప్రత్యయ నిరూపితమేవ అంగత్వం కిల. ఇయత్ నామ వతు తన్నిరూపితం అంగత్వం స్త్రీ శబ్దస్య నాస్తి. కుతః స్త్రీ శబ్దాత్ అయం ప్రత్యయః న విహితః, ఇదం శబ్దాద్ విహితః. అతః అత్ర దోషः నాస్తి. విధిగ్రహణస్య ఫలాంతరం ఉచ్యతే భనక్తి. భంజధాతోః వృధాదిభ్యః శ్నం తస్మిన్ పరే భ ఇత్యస్యాపి అంగత్వం స్యాత్. యది అంగత్వం అతో దీర్ఘో యై ఇతి దీర్ఘాపత్తిః దోషः. అతః తద్వారణాయ విధిగ్రహణం. తత్ర శ్రమి పరే ఇది నాస్తి. శ్రమి పరే ఇత్యుక్తౌ భవతి. భంజధాతోః శ్నం ప్రత్యయः నతు భ ఇత్యస్మాత్. అతః తస్య అంగత్వం నాస్తి, దీర్ఘాపత్తిః నాస్తి. వికరణ విశిష్టస్య అంగసంజ్ఞా సంపాదనాయ తదాదిగ్రహణం ఇది మూలే ప్రతిపాదితం వర్తతే. యది తదాదిగ్రహణం న స్యాత్ తర్హి భూ భవామి భవిష్యామి భూధాతోః లటి ఉత్తమపురుషైకవచనే భూ ఆమి, లృటి ఉత్తమపురుషైకవచనే భవిష్యామి భవామి ఏవం భవిష్యామి. వికరణ విశిష్టస్య అంగసంజ్ఞా న స్యాత్. అతః వికరణ విశిష్టస్యాపి అంగసంజ్ఞా సంపాదనాయ కిముక్తం తదాదిగ్రహణం. ప్రకృతి మాత్రస్యైవ స్యాత్ తర్హి భవామి అదంతస్య దీర్ఘః న భవేత్ ఇది మూలే ఉక్తం. ఇదానీం తత్ర ఆక్షేపः క్రియతే. మూలే యదుక్తం తత్ నోచితం, మూలే ఉక్తం తత్ నోచితం. కుతః తత్ర కః దోషः ఉక్తः భవామి. అత్ర యది వికరణ విశిష్టస్య అంగసంజ్ఞా న స్యాత్ తర్హి
दीर्घः न भवेत्। केन सूत्रेण? अतो दीर्घो ययि अदन्तस्य अङ्गस्य दीर्घः स्यात्, दीर्घः न भवेत् इति किल। परन्तु दीर्घारम्भ सामर्थ्यात् अत्र दीर्घः भविष्यति। अनेन अभिप्रायेण शेखरकृत तदादिग्रहणस्य फलान्तरम् उक्तं वर्तते। अत्र दोषः नास्ति। भवामि दीर्घारम्भ सामर्थ्यात् तत्र दीर्घः भविष्यति। करोमि तदादिग्रहणस्य प्रयोजनं विकरणविशिष्टस्य। क्रीधातोः तनादि कृभ्य उः, मिप्रत्ययः उप्रत्ययः विकरणप्रत्ययः। उभयत्र ऋकारस्य उकारस्य गुणः करोमि इति रूपम्। अत्र तदादिग्रहणं यदि न स्यात् तर्हि विकरणविशिष्टस्य अङ्गसंज्ञा न स्यात्, तर्हि मिपि विकरणस्य उ इति तस्य गुणः न भवेत्। करोमि इति रूपं न सिद्ध्येत्। यस्मात् प्रत्ययविधिः प्रत्यये इति वर्तते। प्रत्यये इति किमर्थं? प्रत्ययविशिष्टस्य ततोप्यधिकस्य वा मा भूत् इति। यस्मात् प्रत्ययविधिः तदङ्गम् इत्येव भवतु, तर्हि यस्मात् प्रत्ययः नाम प्रत्ययः श्रुतः, प्रत्ययस्य श्रुतत्वेन तत्पर्यन्तमेव भविष्यति अङ्गसंज्ञा। अतः प्रत्ययग्रहणस्य का वा आवश्यकता इति प्रश्नः जायते। समाधानमुच्यते प्रत्ययविधिः, प्रत्ययः श्रुतः, श्रुतत्वेपि तद्विशिष्टस्य अङ्गसंज्ञा प्राप्नोति। प्रत्यये इति नास्ति, तर्हि प्रत्ययविशिष्टस्य अङ्गसंज्ञा प्राप्नोति। प्रत्यये श्रुते प्रत्यये परे तद्विशिष्टस्य अङ्गसंज्ञा प्राप्नोति। न केवलं तद्विशिष्टस्य, ततोप्यधिकस्य अङ्गसंज्ञा प्राप्नोति। अर्थात् निरवधिकम् अङ्गसंज्ञं भवेत्। अतः अवधि कल्पनाया प्रत्यये परे ततः पूर्वतनस्यैव शब्दस्वरूपस्य अङ्गसंज्ञा, प्रत्ययविशिष्टस्य अङ्गसंज्ञा मा भूत्। किं प्रयोजनं? वव्रश्च। यदि प्रत्यये इति पदं न स्यात् तर्हि अङ्गसंज्ञायाः अनैमित्तिकत्वं। तर्हि उरत् इति सूत्रम् अङ्गाधिकारस्थं भवति। अङ्गाधिकारस्थत्वेपि प्रत्ययपरत्व आक्षेपः, प्रत्ययपरत्व आक्षेपः तत्र नास्ति। अर्थात् प्रत्ययपरत्वाक्षेप असम्भवात्। कुतः? उरत् इति सूत्रस्य अङ्गाधिकारस्थत्वेपि प्रत्यये इति नास्ति, अतः प्रत्ययपरत्वाक्षेपः तत्र न सम्भवति। तदानीम् उरदत्वस्य परनिमित्तकत्वाभावेन अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावः तत्र न प्रवर्तेत। अयं दोषः। स्थानिवद्भावाप्रवृत्तौ को वा दोषः? वव्रश्च, व्रश्च धातोः लिट् प्रथमपुरुषैकवचनं द्वित्वं व्रश्च व्रश्च लिट्यभ्यासस्योभयेषाम् अभ्यासरेफस्य सम्प्रसारणेन ऋकारः वृश्च व्रश्च आ उरत् अनन्तरं रपरत्वं हलादिशेषः वव्रश्च। अत्र उरदत्वस्य परनिमित्तकत्वं नास्ति। कुतः? प्रत्यये इति पदं नास्ति, तर्हि अचः परस्मिन् इति स्थानिवद्भावः न प्रवर्तेत। यदि न प्रवर्तेत सम्प्रसारणपरत्वाभावेन न सम्प्रसारणे सम्प्रसारणम् इति निषेधस्य प्रवृत्तिः नास्ति, तर्हि वकारस्य सम्प्रसारणापत्तिः दोषः। अतः प्रत्ययग्रहणं किमर्थम्? उरदत्वस्य परनिमित्तकत्व सम्पादनं, न सम्प्रसारणे सम्प्रसारणम् इति सम्प्रसारणनिषेधस्य तत्र प्रवृत्तिः वव्रश्च इति इष्टं सिद्ध्यति।
दोषान्तरमुच्यते राजपुरुषः न लोपापत्तिः नाम वव्रश्च इति अन्यथा अर्थात् प्रकारान्तरेणापि साधयितुं शक्यते कथम् इत्युक्तौ न सम्प्रसारणे सम्प्रसारणम् इति सम्प्रसारणनिषेधकं न सम्प्रसारणाश्रयस्य पूर्वरूपस्य प्रतिषेधः इति पक्षे उभयोरपि अभ्यासयनोः सम्प्रसारणं भवति अर्थात् वकारस्य एवं रेफस्यापि परस्य पूर्वरूपम् अनन्तरं यणादेशः तर्हि व ऋकारः वुरत् प्रपरत्वं हलादिशेषः वव्रश्च इष्टं सिद्ध्यति अतः एतत् उदाहरणं भवितुं नार्हति इत्युक्तौ अतएव राजपुरुषः न लोपानापत्तिः इति प्रयोजनान्तरं प्रदर्शितम् सुप्तिङन्तमिति पदसंज्ञायाः अङ्गकार्यत्वं कुतः ङसन्तस्य अङ्गसंज्ञा अङ्गस्य पदसंज्ञा तर्हि नलुमताङ्गस्य निषेधः प्रत्ययलक्षणनिषेधः पदत्वं नास्ति राजन् न लोपः न भवेत् तदर्थं प्रत्यये अन्यत् प्रयोजनं ततोप्यधिकस्य वा ततोप्यधिकस्य मा भूत् देवदत्तः वोदनमपाक्षीत् वाक्यसंस्कार पक्षे देवदत्तासु वोदनं वोदन अं पच लङ् अत्र सुप्रत्यय निरूपित अंगसंज्ञा कस्य वर्तते तस्य देवदत्त इत्यस्य यथा वर्तते पच पर्यन्तं तर्हि धातुत्वं देवदत्तात् पूर्वम् अडागमः देवदत्तात् पूर्वं भवेत् अयं दोषः अन्यत् सूत्रं टाङसिङसामिनात्स्याः टाङसिङसाम् अस्य स्थानित्वम् इनात्स्याः अस्य आदेशत्वम् अंगस्य इत्यधिक्रियते पंचम्य षष्ट्यन्तं भवति अंगस्येति षष्ट्यन्तम् अतः अतोभिस ऐस् अतः इति पंचम्यन्तम् अनुवर्तते सामानाधिकरण्यानुरोधात् अंगस्येति पंचम्या विपरिणम्यते अतः अतः इति अंगात् पंचम्यन्ततया विपरिणम्यते अतः इति अंगात् इत्यस्य विशेषणं विशेषणत्वात् तदन्त विधिः अदन्तात् अंगात् अयमेकः पक्षः विभक्ति विपरिणामे गौरवं वर्तते इति धिया सिद्धांत पक्षः उच्यते अंगस्य षष्ट्यन्तमेव भवतु षष्ट्याः निमित्त निमित्ति भावरूपः संबन्धः वर्तते तदानीं सूत्रार्थः कथं वर्तते अदन्तादङ्गादिति नास्ति अतः परेषाम् अंगनिमित्त तादीनाम् इनात्स्याः भवन्ति इति यदि अदन्तादङ्गात् इति पूर्वस्मिन् पक्षे यः अर्थः उक्तः यदि सः स्वीक्रियेत तर्हि ब्राह्मणभिस्सा ब्राह्मणानां भिस्सा नाम अन्नम् अत्र अतिप्रसङ्गः भिस् अस्य ऐसादेशापत्तिः दोषः तस्य वारणं कथम् अंगसंज्ञा निमित्तकत्वाभावेन अत्र ब्राह्मणभिस्सा भिसः प्रत्ययत्वं नास्ति अंगसंज्ञा निमित्तकत्वं नास्ति अतः दोषः नास्ति अत्र आक्षेपः क्रियते नलुमताङ्गस्य इति निषेधः वर्तते तर्हि लुप्तप्रत्यय निरूपित अंगसंज्ञा ब्राह्मण इति अदन्तस्य नोपपद्यते किल ब्राह्मण इत्यस्य अंगसंज्ञैव नास्ति अतः अदन्तादङ्गात् परत्वं नास्ति इति आक्षेपः कृतः तस्य समाधानम् उच्यते युवोरणाकौ इति सूत्रस्थं भाष्यं परिशीलनीयम् तत्र अंगसंज्ञायां नलुमतेति निषेधः न प्रवर्तते इति स्पष्टतया उक्तम् अंगसंज्ञायाः अंगत्वावच्छिन्नोद्देश्यक कार्यत्वं नास्ति अंगत्वावच्छिन्नोद्देश्यक कार्यत्वाभावेन
అత్ర నలుమతాంగస్య इति निषेधः न प्रवर्तते। पुनः आक्षेपः क्रियते अर्थवद्ग्रहणेनानर्थकस्य एवं प्रत्ययग्रहण परिभाषा प्रकृते भिसः प्रत्ययत्वं नास्ति अतो भिस ऐस् तत्र अर्थवतः ग्रहणं प्रत्ययस्य ग्रहणम् इति चेत् प्रत्ययस्यैव ग्रहणम् इत्युच्यते तर्हि टाङसिङसामिनात्स्याः अंगाधिकारपाठः व्यर्थः स्यात् अदन्तादङ्गादिति व्याख्यानमपि निष्फलं स्यात्। अंगाधिकारे अतो भिस ऐस् इति सूत्रं पठितं वर्तते तस्य किं प्रयोजनम् इत्युक्तौ ब्राह्मणभिस्सा इत्यत्र दोषवारणमेव प्रयोजनम् इत्युक्तौ उच्यते अंगस्य इति यदि नास्ति तर्हि अतः परस्य भिसः ऐस् इत्यर्थः स्यात् तर्हि अतिप्रसङ्गः। अतः अंगसंज्ञानिमित्तस्य इत्येव वक्तव्यम्। अंगसंज्ञानिमित्तस्य एवं कथने ब्राह्मण भिस्सा भिसः भिस्सा इत्यत्र भिसः अंगसंज्ञानिमित्तकत्वं नास्ति इति न दोषः। अन्यत् सूत्रं सुपि च सुपि ययि इत्यनुवर्तते सुपि इत्यस्य विशेषणम् एवञ्च ययादौ सुपि परे अदन्तादङ्गात् परस्य अदन्तात् अदन्तस्य अङ्गस्य ययादौ सुपि परे किं विधीयते दीर्घः विधीयते। अदन्तस्य अङ्गस्य दीर्घः ययादौ सुपि परे रामाय रामा ङेर्यः रामा ये रामा य ययादि सुपरत्वेन अत्र दीर्घे रामाय इति रूपम्। अत्र यस्मिन् विधिस्तदा दावल्ग्रहणे उभयोरपि विशेष अत्र विशेषणस्य सप्तम्यन्तत्वं विशेष्यस्यापि सप्तम्यन्तत्वं विशेषणस्य अत्र सप्तम्यन्तत्वेन यस्मिन् विधिस्तदा दावल्ग्रहणे अनया परिभाषया अनेन सूत्रेण अत्र अनेन वचनेन अत्र तदादि विधिः।